विष्णुकवचं श्रीगणेशाय नमः। नारद उवाच भगवन् सर्वधर्मज्ञ कवचं यत्प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो। सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं मह्यं परं स्नेहाद् वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहम् यद्धृत्वा पठनाद् ब्रह्मा सृष्टिं वितनुते ध्रुवम् यद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयम् पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवेत् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरदृप्तान् जघानैव पठनाद्धारणाद्यतः। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमयाप्नुयुः। इदं कवचमत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवापुनुयात्। त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु नमो नारायणाय च भालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः। क्लीं पायाच्छ्रोत्रयुग्मं चैकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदा घ्राणं गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहा हननं मम। अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनवल्लभाय स्वाहा भुजद्वयम्। क्लीं ग्लैं क्लीं श्यामलाङ्गाय नमः स्कन्धौ दशाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णो मां गतोऽवतु। हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम। गोपालायाग्निजायान्तं कुक्षियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः। कृष्णगोविन्दकौपातां स्मराद्यौगे युतौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्वयाक्षरोऽवतु। पृष्ठं क्लीं कृष्णकं गल्लं क्लीं कृष्णाय द्विठान्तकः। शक्तिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम्। ऊरु सप्ताक्षरः पायात् त्रयोदशाक्षरोऽवतु। श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभदन्ततः। भाय स्वाहेति पायुं वै क्लीं ह्रीं श्रीं सदसार्णकः। जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दशाक्षरः। त्रयोदशाक्षरः पातु जङ्घे चक्राद्युदायुधः। अष्टादशाक्षरो ह्रीं श्रीं पूर्वकोविंशदर्णकः। सर्वाङ्गं मे सदा पातु द्वारकानायको बली। नमो भगवते पश्चाद् वासुदेवाय तत्परम्। ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु। श्रीं ह्रीं क्लीं च दशार्णस्तु ह्रीं क्लीं श्रीं षोडशार्णकः। गदाद्यायुधो विष्णुर्मग्नेर्दिश रक्षतु। ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु। तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु। क्लीं ह्रसिके पदंसाय नमो मां वरुणोऽवतु। अष्टादशार्णः कामान्तो वायव्ये मां सदावतु।
श्रीमायाकामकृष्णाय गोविन्दाय द्विठो मनुः द्वादशरणात्मको विष्णुरुत्तरे मां सदावतु वाग्भयं कामकृष्णाय ह्रीं गोविन्दाय तत्परम् श्रीगोपीजनवल्लभान्ताय स्वाहा हस्तौ ततः द्वाविंशत्याक्षरो मन्त्रो मामैशान्ये सदावतु कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं नमामि देवकी पुत्रं नृत्यराजनमाच्युतं द्वात्रिंशदक्षरो मन्त्रोऽप्यधो मां सर्वदावतु कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयात् एषा मां पातु चोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणमुखाच्छ्रुतं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुं प्रणम्य विधिवत् कवचं प्रपठेत्ततः सकृद्विस्तीर्य यथा ज्ञानं स हि सर्वतपोमयः मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः हवनादीन् दशांशेन कृत्वा तत्साधयेद्ध्रुवं यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याविधानतः स्पर्धामुद्धूय सततं लक्ष्मीर्वाणी वसेत्ततः पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् 10 वर्षसहस्राणि पूजायाः फलमापुनुयात् भूर्जे विलिख्याङ्गुलिकां स्वर्णस्थां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादाच्छिन्यं भुवस्तथा कलां नारहन्ति तान्येव सकृदुच्चारणात्ततः कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोक्यं शोभयत्येव त्रैलोक्यविजयी भवेत् इदं कवचमज्ञात्वा यज्ञेद्यः पुरुषोत्तमं शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति नारद उवाच भगवन् सर्वधर्मज्ञ कवचं यत्प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं मह्यं परं स्नेहाद् वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहं यद्धृत्वा पठनात् ब्रह्मा सृष्टिं वितनुते ध्रुवं यद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवित् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरदृप्तान् जघानैव पठनाद्धारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यमयाप्नुयुः इदं कवचमत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवापुनुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु नमो नारायणाय च
भालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छ्रोत्रयुग्मं चैकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदाघ्राणं गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहा हननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनवल्लभाय स्वाहा भुजद्वयम् क्लीं ग्लैं क्लीं श्यामलाङ्गाय नमः स्कन्धौ दशाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णो मां गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम गोपालायाग्निजायान्तं कुक्षियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः कृष्णगोविन्दकौपातां स्मराद्यौगे युतौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्वयाक्षरोऽवतु पृष्ठं क्लीं कृष्णकं गल्लं क्लीं कृष्णाय द्विठान्तकः शक्तिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम् ऊरु सप्ताक्षरः पायात् त्रयोदशाक्षरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभदन्ततः भाय स्वाहेति पायुं वै क्लीं ह्रीं श्रीं सदसार्णकः जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दशाक्षरः त्रयोदशाक्षरः पातु जङ्घे चक्राद्युदायुधः अष्टादशाक्षरो ह्रीं श्रीं पूर्वको विंशदर्णकः सर्वाङ्गं मे सदा पातु द्वारकानायको बली नमो भगवते पश्चाद् वासुदेवाय तत्परम् ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु श्रीं ह्रीं क्लीं च दशार्णस्तु ह्रीं क्लीं श्रीं षोडशार्णकः गदाद्यायुधो विष्णुर्मग्नेर्दिश रक्षतु ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु क्लीं ह्रसिके पदं साय नमो मां वरुणोऽवतु अष्टादशार्णः कामान्तो वायव्ये मां सदावतु श्रीं मायाकामकृष्णाय गोविन्दाय द्विठो मनुः द्वादशर्णात्मको विष्णुरुत्तरे मां सदावतु वाग्भयं कामकृष्णाय ह्रीं गोविन्दाय तत्परम् श्रीगोपीजनवल्लभान्ताय स्वाहा हस्तौ ततः द्वाविंशत्याक्षरो मन्त्रो मामैशान्ये सदावतु कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं नमामि देवकी पुत्रं नृत्यराजनमाच्युतं द्वात्रिंशदक्षरो मन्त्रो अप्यधो मां सर्वदावतु कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयात् एषा मां पातु चोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणमुखाच्छ्रुतं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुं प्रणम्य विधिवत् कवचं प्रपठेत्ततः सकृद्विस्तीर्य यथा ज्ञानं स हि सर्वतपोमयः मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः हवनादीन् दशांशेन कृत्वा तत्साधयेद्ध्रुवं यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः
स्पर्धामुद्धूय सततं लक्ष्मीर्वाणे वसेत्ततः पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् 10 वर्षसहस्राणि पूजायाः फलमापुनुयात् भूर्जे विलिख्याङ्गुलिकां स्वर्णस्थां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादाच्छिण्यं भुवस्तथा कलां नारहन्ति तान्येव सकृदुच्चारणात् ततः कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोक्यं शोभयत्येव त्रैलोक्यविजयी भवेत् इदं कवचमज्ञात्वा यज्ञेद्यः पुरुषोत्तमं शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति नारद उवाच भगवन् सर्वधर्मज्ञ कवचं यत्प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं मह्यं परं स्नेहाद् वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहं यद्धृत्वा पठनाद् ब्रह्मा सृष्टिं वितनुते ध्रुवं यद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवित् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरदृप्तान् जघानैव पठनाद्धारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यमयाप्नुयुः इदं कवचमत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवापुनुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु नमो नारायणाय च भालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छ्रोत्रयुग्मं चैकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदाघ्राणं गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहा हननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनवल्लभाय स्वाहा भुजद्वयं क्लीं ग्लैं क्लीं श्यामलाङ्गाय नमः स्कन्धौ दशाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णो मां गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम गोपालायाग्निजायान्तं कुक्षियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः कृष्णगोविन्दकौपातां स्मराद्यौगे युतौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्वयाक्षरोऽवतु पृष्ठं क्लीं कृष्णकं गल्लं क्लीं कृष्णाय द्विठान्तकः शक्थिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम् ऊरु सप्ताक्षरः पायात् त्रयोदशाक्षरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभदन्ततः भाय स्वाहेति पायुं वै क्लीं ह्रीं श्रीं सदसार्णकः जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दशाक्षरः त्रयोदशाक्षरः पातु जङ्घे चक्राद्युदायुधः
अष्टादशाक्षरो ह्रीं श्रीं पूर्वको विंशदर्णकः सर्वाङ्गं मे सदा पातु द्वारकानायको बली। नमो भगवते पश्चाद्वासुदेवाय तत्परम् ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु। श्रीं ह्रीं क्लीं च दशार्णस्तु ह्रीं क्लीं श्रीं षोडशार्णकः गदाद्यायुधो विष्णुर्मग्नेर्दिश रक्षतु। ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु। तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु। क्लीं ह्रसिके पदंसाय नमो मां वरुणोऽवतु। अष्टादशार्णः कामान्तो वायव्ये मां सदावतु। श्रीं मायाकामकृष्णाय गोविन्दाय द्विठो मनुः द्वादशर्णात्मको विष्णुरुत्तरे मां सदावतु। वाग्भयं कामकृष्णाय ह्रीं गोविन्दाय तत्परम् श्रीगोपीजनवल्लभान्ताय स्वाहा हस्तौ ततः। द्वाविंशत्याक्षरो मन्त्रो मामैशान्ये सदावतु। कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं नमामि देवकीपुत्रं नृत्यराजनमाच्युतं। द्वात्रिंशदक्षरो मन्त्रोऽप्यधो मां सर्वदावतु। कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयात्। एषा मां पातु चोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं। त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणमुखाच्छ्रुतं। तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुं प्रणम्य विधिवत् कवचं प्रपठेत्ततः। सकृद्विस्तीर्य यथा ज्ञानं स हि सर्वतपोमयः। मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः। शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः। हवनादीन् दशांशेन कृत्वा तत्साधयेद्ध्रुवं। यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं। मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याविधानतः। स्पर्धामुद्धूय सततं लक्ष्मीर्वाणी वसेत्ततः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत्। 10 वर्षसहस्राणि पूजायाः फलमाप्नुयात्। भूर्जे विलिख्याङ्गुलिकां स्वर्णस्थां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः। अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादाच्छिण्यं भुवस्तथा। कलां नारहन्ति तान्येव सकृदुच्चारणात्ततः। कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः। त्रैलोक्यं शोभयत्येव त्रैलोक्यविजयी भवेत्। इदं कवचमज्ञात्वा यज्ञेद्यः पुरुषोत्तमम्। शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति। नारद उवाच भगवन् सर्वधर्मज्ञ कवचं यत्प्रकाशितं। त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो। सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं। नारायणेन कथितं कृपया ब्रह्मणे पुरा। ब्रह्मणा कथितं मह्यं परं स्नेहाद् वदामि ते। अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहम्। यद्धृत्वा पठनाद् ब्रह्मा सृष्टिं वितनुते ध्रुवम्।
यद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयम् पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवेत् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरदृप्तान् जघानैव पठनाद्धारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यमयाप्नुयुः इदं कवचमत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवापुनुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु नमो नारायणाय च भालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छ्रोत्रयुग्मं चैकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदाघ्राणं गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहा हननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनवल्लभाय स्वाहा भुजद्वयम् क्लीं ग्लैं क्लीं श्यामलाङ्गाय नमः स्कन्धौ दशाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णो मां गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम गोपालायाग्निजायान्तं कुक्षियुग्मं सदावतु क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः कृष्णगोविन्दकौपातां स्मराद्यौगे युतौ मनुः अष्टाक्षरः पातु नाभिं कृष्णेति द्वयाक्षरोऽवतु पृष्ठं क्लीं कृष्णकं गल्लं क्लीं कृष्णाय द्विठान्तकः शक्तिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम् ऊरु सप्ताक्षरः पायात् त्रयोदशाक्षरोऽवतु श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभदन्ततः भाय स्वाहेति पायुं वै क्लीं ह्रीं श्रीं सदसार्णकः जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दशाक्षरः त्रयोदशाक्षरः पातु जङ्घे चक्राद्युदायुधः अष्टादशाक्षरो ह्रीं श्रीं पूर्वकोविंशदर्णकः सर्वाङ्गं मे सदा पातु द्वारकानायको बली नमो भगवते पश्चाद् वासुदेवाय तत्परम् ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु श्रीं ह्रीं क्लीं च दशार्णस्तु ह्रीं क्लीं श्रीं षोडशार्णकः गदाद्यायुधो विष्णुर्मग्नेर्दिश रक्षतु ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु तारो नमो भगवते रुक्मिणीवल्लभाय च स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु क्लीं ह्रसिके पदंसाय नमो मां वरुणोऽवतु अष्टादशार्णः कामान्तो वायव्ये मां सदावतु श्रीं मायाकामकृष्णाय गोविन्दाय द्विठो मनुः द्वादशर्णात्मको विष्णुरुत्तरे मां सदावतु वाग्भयं कामकृष्णाय ह्रीं गोविन्दाय तत्परम् श्रीगोपीजनवल्लभान्ताय स्वाहा हस्तौ ततः द्वाविंशत्याक्षरो मन्त्रो मामैशान्ये सदावतु कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं नमामि देवकी पुत्रं नृत्यराजनमाच्युतं द्वात्रिंशदक्षरो मन्त्रो अप्यधो मां सर्वदावतु कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयात्
एषा मां पातु चोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं ब्रह्मणा कथितं पूर्वं नारायणमुखाच्छ्रुतं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुं प्रणम्य विधिवत् कवचं प्रपठेत्ततः सकृद्विस्तीर्य यथा ज्ञानं स हि सर्वतपोमयः मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः हवनादीन् दशांशेन कृत्वा तत्साधयेद्ध्रुवं यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याविधानतः स्पर्धामुद्धूय सततं लक्ष्मीर्वाणी वसेत्ततः पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् 10 वर्षसहस्राणि पूजायाः फलमापुनुयात् भूर्जे विलिख्याङ्गुलिकां स्वर्णस्थां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादाच्छिण्यं भुवस्तथा कलां नारहन्ति तान्येव सकृदुच्चारणात्ततः कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोक्यं शोभयत्येव त्रैलोक्यविजयी भवेत् इदं कवचमज्ञात्वा यज्ञेद्यः पुरुषोत्तमं शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति नारद उवाच भगवन् सर्वधर्मज्ञ कवचं यत्प्रकाशितं त्रैलोक्यमङ्गलं नाम कृपया कथय प्रभो सनत्कुमार उवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं नारायणेन कथितं कृपया ब्रह्मणे पुरा ब्रह्मणा कथितं मह्यं परं स्नेहाद् वदामि ते अतिगुह्यतरं तत्त्वं ब्रह्ममन्त्रौघविग्रहं यद्धृत्वा पठनाद् ब्रह्मा सृष्टिं वितनुते ध्रुवं यद्धृत्वा पठनात् पाति महालक्ष्मीर्जगत्त्रयं पठनाद्धारणाच्छम्भुः संहर्ता सर्वमन्त्रवित् त्रैलोक्यजननी दुर्गा महिषादिमहासुरान् वरदृप्तान् जघानैव पठनाद्धारणाद्यतः एवमिन्द्रादयः सर्वे सर्वैश्वर्यमयाप्नुयुः इदं कवचमत्यन्तगुप्तं कुत्रापि नो वदेत् शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् शठाय परशिष्याय दत्त्वा मृत्युमवापुनुयात् त्रैलोक्यमङ्गलस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु नमो नारायणाय च भालं मे नेत्रयुगलमष्टार्णो भुक्तिमुक्तिदः क्लीं पायाच्छ्रोत्रयुग्मं चैकाक्षरः सर्वमोहनः क्लीं कृष्णाय सदाघ्राणं गोविन्दायेति जिह्विकां गोपीजनपदवल्लभाय स्वाहा हननं मम अष्टादशाक्षरो मन्त्रः कण्ठं पातु दशाक्षरः गोपीजनवल्लभाय स्वाहा भुजद्वयं क्लीं ग्लैं क्लीं श्यामलाङ्गाय नमः स्कन्धौ दशाक्षरः क्लीं कृष्णः क्लीं करौ पायात् क्लीं कृष्णो मां गतोऽवतु हृदयं भुवनेशानः क्लीं कृष्णः क्लीं स्तनौ मम
गोपालायाग्निजायान्तं कुक्षियुग्मं सदावतु। क्लीं कृष्णाय सदा पातु पार्श्वयुग्ममनुत्तमः। कृष्णगोविन्दकौपातां स्मराद्यौगे युतौ मनुः। अष्टाक्षरः पातु नाभिं कृष्णेति द्वयाक्षरोऽवतु। पृष्ठं क्लीं कृष्णकं गल्लं क्लीं कृष्णाय द्विठान्तकः। सक्थिनी सततं पातु श्रीं ह्रीं क्लीं कृष्णठद्वयम्। ऊरु सप्ताक्षरः पायात् त्रयोदशाक्षरोऽवतु। श्रीं ह्रीं क्लीं पदतो गोपीजनवल्लभदन्ततः। भाय स्वाहेति पायुं वै क्लीं ह्रीं श्रीं सदसार्णकः। जानुनी च सदा पातु ह्रीं श्रीं क्लीं च दशाक्षरः। त्रयोदशाक्षरः पातु जङ्घे चक्राद्युदायुधः। अष्टादशाक्षरो ह्रीं श्रीं पूर्वकोविंशदर्णकः। सर्वाङ्गं मे सदा पातु द्वारकानायको बली। नमो भगवते पश्चाद्वासुदेवाय तत्परम्। ताराद्यो द्वादशार्णोऽयं प्राच्यां मां सर्वदावतु। श्रीं ह्रीं क्लीं च दशार्णस्तु ह्रीं क्लीं श्रीं षोडशार्णकः। गदाद्यायुधो विष्णुर्मग्नेर्दिश रक्षतु। ह्रीं श्रीं दशाक्षरो मन्त्रो दक्षिणे मां सदावतु। तारो नमो भगवते रुक्मिणीवल्लभाय च। स्वाहेति षोडशार्णोऽयं नैऋत्यां दिशि रक्षतु। क्लीं ह्रसिके पदंसाय नमो मां वरुणोऽवतु। अष्टादशार्णः कामान्तो वायव्ये मां सदावतु। श्रीं मायाकामकृष्णाय गोविन्दाय द्विठो मनुः। द्वादशर्णात्मको विष्णुरुत्तरे मां सदावतु। वाग्भयं कामकृष्णाय ह्रीं गोविन्दाय तत्परम्। श्रीगोपीजनवल्लभान्ताय स्वाहा हस्तौ ततः। द्वाविंशत्याक्षरो मन्त्रो मामैशान्ये सदावतु। कालीयस्य फणामध्ये दिव्यं नृत्यं करोति तं। नमामि देवकीपुत्रं नृत्यराजनमाच्युतं। द्वात्रिंशदक्षरो मन्त्रो अप्यधो मां सर्वदावतु। कामदेवाय विद्महे पुष्पबाणाय धीमहि तन्नो नङ्गः प्रचोदयात्। एषा मां पातु चोर्ध्वतः इति ते कथितं विप्र ब्रह्ममन्त्रौघविग्रहं। त्रैलोक्यमङ्गलं नाम कवचं ब्रह्मरूपकं। ब्रह्मणा कथितं पूर्वं नारायणमुखाच्छ्रुतं। तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुं प्रणम्य विधिवत् कवचं प्रपठेत्ततः। सकृद्विस्तीर्य यथा ज्ञानं स हि सर्वतपोमयः। मन्त्रेषु सकलेष्वेव देशिको नात्र संशयः। शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः। हवनादीन् दशांशेन कृत्वा तत्साधयेद्ध्रुवं। यदि स्यात् सिद्धकवचो विष्णुरेव भवेत् स्वयं। मन्त्रसिद्धिर्भवेत्तस्य पुरश्चर्याविधानतः। स्पर्धामुद्धूय सततं लक्ष्मीर्वाणी वसेत्ततः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत्। 10 वर्षसहस्राणि पूजायाः फलमापुनुयात्। भूर्जे विलिख्याङ्गुलिकां स्वर्णस्थां धारयेद्यदि। कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः। अश्वमेधसहस्राणि वाजपेयशतानि च महादानानि यान्येव प्रादाच्छिण्यं भुवस्तथा। कलां नारहन्ति तान्येव सकृदुच्चारणात्ततः। कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः।
त्रैलोक्यं शोभयत्येव त्रैलोक्यविजयी भवेत्। इदं कवचमज्ञात्वा यज्ञेद्यः पुरुषोत्तमम् शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति। शतलक्षं प्रजप्तोऽपि न मन्त्रस्तस्य सिद्ध्यति। श्रीनारद पाञ्चरात्रे ज्ञानामृतसारे त्रैलोक्यमंगलम नाम विष्णु कवचम संपूर्णम। सभी प्रकार के संकटों को दूर करने वाला एवं विजय दिलाने वाला यह स्तोत्र बहुत प्रभावशाली। इसका पाठ आप अवश्य श्रवण करें। और यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं आगामी वीडियो में। जय श्री राम।